श्रीवाराही कवसस्य त्रिलोचन ऋषिः अनुष्टुप् श्रीवाराही देवता औं बीजं क्लौं शक्तिः स्वाका इति कीलकं मम सर्वशत्रुनाशार्थे देविनि योगः ध्यानं ध्यायेन्द्रनीलवर्णावां चन्द्रसूर्याग्निलोचनाः विधिविष्णु हरेन्द्रापि मातृभैरवसेविताः ज्वलन्मणिजनप्रोक्त महुडामाविलम्बिताः अस्त्रशस्त्राणि सर्वाणि तत्तत्कार्योचितानि च एदै समस्तर्विगतं विप्रतिं मुसलं खलं पाद्वाहिमशृङ्गीकवचं मुक्तिमुक्तिफलप्रदं बडे त्रिसन्ध्यं रक्षार्थाम घोरसद्युनिवर्तितं वार्तालिने शिरस्पातुः घोराजीवालमुत्तमं नेत्रे वरागवतना पादो कर्णेन ददान्तनिः कृणामे रुङ्गनी पादु मुखं मे पादु जन्तनिः पादु मे मोगिनी दिक्तां स्कम्भिने गन्धमातृतात् स्कन्देले मे वञ्जनी पातु भुजलमखितवाहनाः शङ्कारुडाकले पातुः कुशेल कृष्णक्रञ्चिताः नादिञ्जसन्धिनी पादु पृष्ठदेशेदद्रिणीः दट्कं बाधुस्तुकट्यां मे नेत्रं बाधु सप्तवेदिनीः कुतं मे क्रोधिनी बाधु प्रगणं स्कम्भिनी तथाः चण्डो गण्डसौरयुगं दानुनि शत्रुमर्दिनी जङ्गाध्वजं वक्त्रकाली महाकालिस्तकुल्भयोः पादाद्यङ्गुली पर्यन्तं पादुषोन्मत्तभैरवीः सर्वाङ्गमे तथा भातु कालसङ्घर्षणी तथाः युक्तायुक्तस्तदिदं नित्यं सर्वभावप्रमुत्स्ते सर्वे समर्थयं युक्तो दत्तरक्षणदत्तरो समस्तदेवता सर्वं स्वयं विष्णोल्यपुरार्तने सर्वशत्रुविनाशाय स्तुलिना निर्मितं पुरः सर्वभक्तजनास्त्रीय सर्वविद्वेषसङ्कतीः वाराजीकवदं नित्यं त्रिसत्यं यत्पदे नरः तदाविदं बोधगणः वृद्धि स्मृति गदाक्षणः अब्धशत्रुचोरादि गृहदोषार्थसम्भवाः मातापुत्रं यदा स्वस्यं धेनो भक्षवेलोचनो तदाङ्गं मे वारागी रक्ष रक्षादि सर्वतः।